त्वमेव ब्रह्मा त्वमेव विष्णु त्वमेव रुद्रः पिनाकपाणि त्वमेव सर्वं मम देव देव नमस्तु ते शङ्कर विश्वरूप ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवः। ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ नमः अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वतः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमः बलविकरणाय नमः बलाय नमः बलप्रमथनाय नमः सर्वभूतदमनाय नमः। आतो न इन्द्रक्षुमन्तम् चित्रम् ग्राभम् सङ्गृभाय महाहस्तेन दक्षिणेन विद्माहित्वा तु विकूर्मिन् तु विदेष्णम् तु विमघम् तु विमात्रमवोभिः न हित्वा शूरदेवानमर्ता सोदित्सन्तम् भीमन्नगाम् वारयन्ते एतोऽन्विन्द्रम् स्तवामेशानम् वस्वस्वराजम् न राधसामर्धिषन्नः प्रस्तोषदुपगासि षट्स्रवत्सामगीयमानम् अभिराधसा जुगुरत् आनो भरदक्षिणेनाभिसव्येन प्रमृश इन्द्रमानो वसोर्निर्भाग उपक्रमस्वाभरधृषताधृष्णो जनानाम् अदाशूष्टरस्य वेदाः इन्द्रय उनुते अस्ति वाजो विप्रेभिः सनित्वः अस्माभिः सुतम् सनुहि सद्यो युवस्ते वाजा अस्मभ्यम् विश्वश्चन्द्राः वशैश्च मक्षूजरन्दे ॐ विभूषित भवानि शङ्कर भवभयनाश भोळा शङ्कर। ॐ नमः शिवाय शिवाय नमः। ॐ नमः शिवाय शिवाय नमः। अग्नेरप्नासः समिदस्तु भद्राग्निर्महीरोदासी आविवेशा अग्निरेकम् चोदयत् समत्स्वग्निर्भृत्राणि दयते पुरूणि अग्निर्हत्यञ्जरातः कर्णामावाग्निरध्यो निरादहज्जरूथम् अग्निरत्रिम् घर्म ऊरुष्यदन्तरग्निर्नृमेधम् प्रजया आसृजत्सम्
अग्निर्दात्रवीणम् वीरपेशा अग्निर्षञ्जः सहस्रासनोति अग्निर्दिवि हव्यमातानाग्नेर्धामानि बिभृता पुरुत्रा अग्निमुक्थैर्षायो विह्वायन्तेऽग्निर्नरो जामानि बाधितासाः अग्निम् वयो अन्तरिक्षे पतन्तोऽग्निः सहस्रापरीयाति गोनाम् अग्निम् विशा ईळते मानुषीर्या अग्निम् मनुषो नहुषो विजाताः